हृद्यास्मः वेदमसो वदध्य मित्रं देवं मित्रधेयन्नो अस्तु। अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः। चित्रं नक्षत्रमुदघा पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्रयेधिपतिभिर्देवयानैः हिरण्यैर्विदधैरन्तरिक्षे। हृद्यास्मः वेदमसो वदध्य मित्रं देवं मित्रधेयन्नो अस्तु। अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः। चित्रं नक्षत्रमुदघा पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्रयेधिपतिभिर्देवयानैः हिरण्यैर्विदधैरन्तरिक्षे। हृद्यास्मः वेदमसो वदध्य मित्रं देवं मित्रधेयन्नो अस्तु। अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः। चित्रं नक्षत्रमुदघा पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्रयेधिपतिभिर्देवयानैः हिरण्यैर्विदधैरन्तरिक्षे। हृद्यास्मः वेदमसो वदध्य मित्रं देवं मित्रधेयन्नो अस्तु। अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः। चित्रं नक्षत्रमुदघा पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्रयेधिपतिभिर्देवयानैः हिरण्यैर्विदधैरन्तरिक्षे। मित्राय स्वाहा नूरादेभ्यः स्वाहा मित्रदेयाय स्वाहा विजित्यै स्वाहा। मम अनुराधा नक्षत्रदोषवशात् सम्भावित समस्तदोषान् नाशय नाशय सर्वकार्यानुकूलं प्रयच्छ प्रयच्छ। विपरीतं यदुत्थितं भयं तत्सर्वं शमय शमय स्वाहा। अनुराधा नक्षत्रदेवतायै मित्राय नमः। ॐ शान्तिः शान्तिः शान्तिः।